Chapter 3, Sloka 4. न कर्मणा मणारम्भात् न कर्मणा मणारम्भात् न कर्मणा मणारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते नैष्कर्म्यं पुरुषोऽश्नुते नैष्कर्म्यं पुरुषोऽश्नुते न कर्मणा मणारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न कर्मणा मनारम्भात् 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 नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यसनादेव न च संन्यसनादेव न च संन्यसनादेव सिद्धिं समधिगच्छति सिद्धिं समधिगच्छति सिद्धिं समधिगच्छति न च संन्यसनादेव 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 सिद्धिं समधिगच्छति न कर्मणा मणारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यसनादेव सिद्धिं समधिगच्छति. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.